श्रीरावकवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैहितेयं करालास्यं लोकानां भयप्रदं नीलाम्बरशिरः पातु ललाटं लोकबन्धितः चक्षुषी पातु मे राहुः श्रोत्रे त्वद्शरीरवान्। नासिका मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वा मे सिंहविकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरकरौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विदुन्तुदः कटिं मे विकटः पातु पूरो मे सुरपूजितः स्वर्भानुर्जालुनी पातु चन्द्रे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे वीषणाकृतिः सर्वाण्यङ्गानि मे पातु कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। इति श्रीमहाभारते धृतराष्ट्रसञ्जयसंवादे द्रोणपर्वणि आहुकवचम् सम्पूर्णम्।